ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 17 श्लोका 8। तावत् तावत् विबोधविमलं प्रणुवन्तम् एनं प्रणुवन्तमेनं तावत् विबोधविमलं प्रणुवन्तमेनं अभाषथाः अभाषथास्त्वम् अवगम्य तदीयभावम् आभाषतास्त्वमवगम्य तदीयभावम् तावत् विबोधविमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः राज्यं चिरं समनुभूय भजस्व भूयः सर्वोक्तरं ध्रुवपदं विनिवृत्तिहीनं सर्वोक्तरं ध्रुवपदं विनिवृत्तिहीनं राज्यं चिरं समनुभूय भुजस्व भूयः सर्वोक्तरं ध्रुवपदं विनिवृत्तिहीनं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोक्तरं ध्रुवपदं विनिवृत्तिहीनं तावत् विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भुजस्व भूयः सर्वोक्तरं ध्रुवपदं विनिवृत्तिहीनं तावत् विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोक्तरं ध्रुवपदं विनिवृत्तिहीनम् तावत् विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयमानम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोक्तरं ध्रुवपदं विनिवृत्तिहीनम् तावत् विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोक्तरं ध्रुवपदं विनिवृत्तिहीनम्